शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम्। सरल संस्कृतगीताश्रवणाय सर्वेषां स्वागतम्। वयमिदानीं पञ्चदशाध्यायं पठामः। पञ्चदशाध्यायस्य प्रथमश्लोकः अस्माभिः पठितः गतकक्षायां। प्रथमश्लोकः पठितः। तत्र किं दृष्टम्? समग्रस्य संसारस्य स्थितिं वर्णयितुम् एकं रूपकं तत्र स्वीकृतं। रूपकम् इत्युक्ते आङ्ग्लभाषायां मेटफर् इति वदामः खलु। रूपकं स्वीकृत्य अथवा रूपकमाश्रित्य समग्रस्य संसारस्य वर्णनं तत्र कृतम्। तत्र किं समग्रसंसारस्य वर्णनं नाम किम्? वयं सर्वे अस्मिन् प्रपञ्चे, संसारः इत्युक्ते प्रपञ्चः इति स्वीकुर्वन्तु। वयं सर्वे प्रपञ्चे स्मः। वयं सर्वे सर्वाणि कर्माणि विविधानि कर्माणि कुर्मः। अनुदिनं विविधानि कर्माणि कुर्मः। फलरूपेण किमपि जन्म प्राप्यते। एतावत्पर्यन्तं सृष्टिकालादारभ्य एतावत्पर्यन्तं वयं ज्ञानं न प्राप्ताः इति कारणादेव पुनः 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 जन्म प्राप्य इदानीम् अस्यां स्थितौ वयम् इदानीं स्मः। एवं मनुष्याः किं कुर्वन्ति? पुनः पुनः कर्माणि कुर्वन्ति, पुनः पुनः जन्म प्राप्नुवन्ति, पुनः पुनः किमपि अन्यत् जन्म। जन्म इत्युक्ते जन्म इति शब्दस्यैव शास्त्रे लोकः इत्यपि वदन्ति। पुनः जन्म इति लोकः। लोकः इति शब्दस्य न तु कश्चित् प्रदेशः, परन्तु जन्म जन्म इत्येव शङ्कराचार्यैः अपि व्याख्यातम्। लोकः इत्युक्ते लोक्यते, अनुभूयते इति जन्म। कुत्र? असुर्यानाम् अते लोकाः इत्यत्र ईशावास्योपनिषदि एकः मन्त्रः वर्तते। तत्र असुर्यानाम् अते लोकाः अन्धेन तमसा वृताः इति मन्त्रः वर्तते। तत्र लोकाः इति शब्दस्य लोक्यन्ते, लोक्यते, लोक्यन्ते, अनुभूयन्ते इति जन्मानि इति तैः लिखितम्। अत्रापि अस्मिन्नेव अर्थे तत्र लोकशब्दः प्रयुक्तः। किं लोकाः? अनेके लोकाः इत्युक्ते किं? मनुष्यजन्म, एवमेव देव, गन्धर्व, किन्नर, किं पुरुष इत्यादि ऊर्ध्वलोकाः सन्ति इति ऊर्ध्वजन्मानि सन्ति। एवमेव अधो अधो जन्मानि सन्ति। तिर्यक् जन्तूनां विषये यदि कश्चित् शूकरजन्म प्राप्नोति, कश्चित् किमपि अन्यत् जन्म प्राप्नोति, किमपि कीटकं जन्म प्राप्नोति, कश्चित् कश्चित् वृक्षरूपेण, कण्टकवृक्षरूपेण अथवा कण्टकगुल्मरूपेण तिष्ठति। इत्येवं वयम् अस्माकं पुराणकथासु अपि शृणुमः। एवं सर्वेषां जनानां भिन्नभिन्नरीत्या तेषां कर्मणाम् अनुसारेण जन्मानि भवन्ति। तस्य समग्रस्य प्रपञ्चस्य जीवानां सर्वेषामपि यदि वर्णनं करणीयं चेत् कीदृशं रूपकं स्वीकरणीयम् इत्युक्ते तत्र वृक्षरूपवर्णनं स्वीकृतमस्ति। वृक्षस्य मूलानि न दृष्टानि। अव्यक्तमूलप्रभवः इति पुराणस्य वाक्यमपि शङ्कराचार्यैः तत्र उदाहृतमासीत्। एवं वृक्षस्य मूलमित्युक्ते अव्यक्तम्। अव्यक्तशब्दस्यैव वेदान्तशास्त्रस्य वयं माया इति कथयामः, वदामः। तत्र मायाकारणादेव, मायायाः परिणामवशादेव अयं प्रपञ्चः इति खलु अस्माकं सिद्धान्तः। न तु ब्रह्मपरिणामवादः, अपि तु मायापरिणामवादः इति। ब्रह्म साक्षात् कारणं न भवति, ब्रह्म विवर्तकारणं भवति इति वेदान्तशास्त्रे वयं वदामः, शृणुमः। एवं तत्र अव्यक्तमूलम्। अनन्तरं च स्कन्धः। स्कन्धः वर्तते, बुद्धिस्कन्धः इति महान् इति तत्र स्कन्धः इति वर्तते। अनन्तरं च शाखाः कीदृशाः सन्ति? प्रथमश्लोके तानि सर्वाण्यपि अवयवाः सर्वे अपि न वर्णिताः। केवलम् ऊर्ध्वमूलम् अधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि इति। वेदाः छन्दांसि अर्थात् वेदाः पर्णानि इव। पर्णानि इति, पर्णानि इत्युक्ते लीव्स् इति वदामः खलु। पर्णानि किं कुर्वन्ति? वृक्षं छादयन्ति, वृक्षस्य स्वरूपं छादयन्ति इति। अत्र वेदाः किं कुर्वन्ति इत्युक्ते अनेकैः प्ररोचनवाक्यैः, अत्यन्तम् उत्तमं भाष्यं तत्र
अनेकैः प्ररोचकैः वाक्यैः अर्थात् एवं करोति चेत् त्वं स्वर्गं प्राप्नोषि, एवं करोति चेत् त्वम् अन्यत् लोकं गमिष्यसि, एवं करोति चेत् त्वं किमपि धनं प्राप्स्यसि अथवा राज्यं प्राप्स्यसि इति अनेकानि प्ररोचनवाक्यानि सन्ति। प्ररोचनवाक्येषु एव पण्डिताः अपि किं मुग्धाः भवेयुः। प्ररोचनवाक्यैः एव सर्वे जनाः आकर्षिताः भवेयुः, मुग्धाः भवेयुः, तत्रैव आकृष्टाः भवेयुः, तत्रैव व्यापृताः तेषु कर्मसु एव व्यापृताः भवेयुः। एवं वृक्षस्य स्वरूपं ज्ञातुं तेषां मनसि अपि नागच्छति। एवं वृक्षस्य रूपं छादयन्ति इति पर्णानि इति तत्र वर्णितमासीत्। छन्दांसि छादनात् छन्दः इति। एवं यस्तं वेद स वेदवित्। यः एतत् जानाति, जानाति इति शब्दस्य किं किं ज्ञातव्यं तत्र? अस्य वृक्षस्य स्वरूपं ज्ञातव्यम्। न तु वेदेषु उक्तानि प्ररोचनवाक्यानि, अपि तु वेदवादरताः पार्थानान्यदस्ति इति वादिनः इति पूर्वं श्रीकृष्णः अपि तादृशान् जनान् सर्वान् अपि तेषां गर्हणं कृतवान्। ते ते अज्ञानिनः। वेदवादेषु वेदानां किम् अर्थवादवाक्यानि एव तथ्यरूपेण एतदेव सत्यम् इति तत् सत्यत्वरूपेण स्वीकृत्य कर्माणि आचरन्ति, पुनः पुनः बद्धाः भवन्ति इति श्रीकृष्णेन उक्तं खलु। अतः यस्तं वेद इत्युक्ते किं जानाति इत्युक्ते तस्य वृक्षस्य अनित्यत्वं। यद्यपि अश्वत्थः अव्ययः, अत्र कांट्रडिक्शन रूपेण उक्तम्, ऑक्सिमोरान् इति आङ्ग्लभाषायां वदन्ति खलु। येषु अश्वत्थः सनातनः। अश्वत्थः इत्युक्ते न श्वः तिष्ठति, ज्ञानानन्तरं क्षणपर्यन्तमपि न तिष्ठति, परन्तु यावत्पर्यन्तं ज्ञानं न जायते तावत्पर्यन्तम् अवश्यं तिष्ठति एव, अवश्यं दृढरूपेण तिष्ठति। एवं तस्य रूपस्य, तस्य वृक्षस्य अन्ये अवयवाः कीदृशाः इति रूपकं स्वीकृतं, परन्तु तत्र वृक्षः इव वर्तते प्रपञ्चः इति वदामः चेत् शाखाः के पल्लवाः के इति प्रश्नः उदेति। अतः शाखाः के पल्लवाः के इत्येवम् उपशाखाः कीदृशाः भवन्ति इत्येवं वर्णनं तत्र अनन्तरश्लोके कृतमस्ति। अनन्तरश्लोके इत्युक्ते द्वितीयश्लोके एतेषां सर्वेषामपि वर्णनं कृतमस्ति। तत्र द्वितीयश्लोकं पठतु श्रीनिवास। तथैवाचार्य। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवाला। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। यदि पदविभागं पश्यामः चेत् अधः च अधश्चोर्ध्वम् इति वर्तते खलु। अत्र अधः च ऊर्ध्वं प्रसुताः तस्य शाखाः गुणप्रवृद्धाः इति एक एव शब्दः, समासः। गुणप्रवृद्धाः अर्थात् गुणैः प्रवृद्धाः। गुणैः इत्युक्ते गुणानां कार्यैः। गुणाः के? सत्त्वरजस्तमो गुणाः तैः प्रवृद्धाः। अर्थात् प्रवृद्धाः इत्युक्ते वृद्धिं प्राप्ताः इति। गुणाः इत्युक्ते गुणानां कार्याणि। गुणानां वशादेव, गुणानां कारणादेव वयं कर्माणि कुर्मः खलु। प्रधानः सत्त्वगुणकार्य कर्माणि करोति। एवं तैः प्रवृद्धाः भवन्ति के? शाखाः। शाखाः इति शब्दस्य अयं शब्दः विशेषणं। प्रसृताः तस्य शाखाः, तस्य वृक्षस्य शाखाः प्रवृद्धाः। कथं प्रवृद्धाः इत्युक्ते गुणप्रवृद्धाः। एवमेव शाखाः विषयप्रवालाः इति शब्दः वर्तते। विषयप्रवालाः इत्यपि शाखाः इति शब्दस्य विशेषणमेव। शाखाः अधश्च ऊर्ध्वञ्च। अधः इत्युक्ते डौन्वर्ड्स्, ऊर्ध्वञ्च इत्युक्ते उपरि, अधः इत्युक्ते नीचैः। तस्य वृक्षस्य शाखाः प्रसृताः इत्युक्ते व्याप्ताः। शाखाः कीदृशाः इत्युक्ते गुणप्रवृद्धाः इति एकं विशेषणं, विषयप्रवालाः इति अन्यत् विशेषणम्। एतावत्पर्यन्तम् एकं वाक्यम्। अनन्तरं च अधश्च, अधः च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। अधः च मनुष्यलोके मूलानि अनुसन्ततानि। मूलानि, पुनः मूलानि इत्युक्ते रूट्स् इति। ऊर्ध्वं मूलम् इत्युक्ते तत् प्रथमं कारणम्। अनन्तरं च पश्चात्
अस्माकं कर्मणां कारणात् अन्यानि मूलानि सन्ति। प्रथमं कारणम् अव्यक्तं माया इति। अनन्तरं च जन्मप्राप्त्यनन्तरम् अस्माकं कर्मणां कारणात् पुनः मूलानि जातानि। कीदृशानि मूलानि इति वक्ष्यति। अधश्च मूलानि अनुसन्ततानि इत्युक्ते व्याप्तानि। कर्मानुबन्धीनि इत्युक्ते कर्मणाम् अनुबन्धरूपेण उत्पन्नानि, कर्मणां रिजल्ट् रूपेण उत्पन्नानि, कर्मणाम् एफेक्ट् अथवा कार्यं रूपेण उत्पन्नानि। वयम् अनेकानि कर्माणि कुर्मः, कर्मणां फलं कीदृशं भवति इति पश्यति। कर्मानुबन्धीनि मनुष्यलोके विशेषतः इति शङ्कराचार्याः लिखन्ति। मनुष्यलोके एव विशेषतः इति। अत्र मनुष्यलोके इत्युक्ते मनुष्यजन्मनि इति। मनुष्यजन्मनि इत्येव किमर्थं स्वीकृतम् इत्युक्ते मनुष्यजन्मनि एव वयं कर्माणि कुर्मः, न तु सूकरजन्मनि अथवा गार्धभजन्मनि। गार्धभजन्मनि किं भवति? यदा कदाचित् यदि कश्चित् गार्धभः शब्दं करोति, तदानीं कश्चित् लगुडं स्वीकृत्य तत् तं किं ताडयति, गार्धभं ताडयति। तदानीं गार्धभः गच्छति। गार्धभः वा शुनकः वा कश्चित् प्रस्तरम् इत्युक्ते शिलाखण्डं स्वीकृत्य क्षिपति इति चिन्तयतु। शिलाखण्डं स्वीकृत्य क्षिपामः चेत् शुनकः किं करोति? तूष्णीं भौ भौ इति कृत्वा धावति। एवं तत्र भोगभूमिः एव तस्य। कर्मभूमिः इत्युक्ते मनुष्यजन्म एव कर्मभूमिः। अन्यानि जन्मानि भोगभूमयः इति। मनुष्यजन्मनि एव वयं कर्माणि कुर्मः, उत्तमानि कर्माणि वा नीचकर्माणि वा कर्माणि कुर्मः, कर्मणामनुसारेण जन्म प्राप्नुमः। अनन्तरं च अन्यानि जन्मानि कीदृशानि इत्युक्ते भोगभूमयः। भोगमित्युक्ते न तु एन्जाय्मेण्ट्, भोग इत्युक्ते कर्मफलभोगः। कर्मफलं स्वीट् वा भवतु बिट्टर् वा भवतु, बिट्टर् फ्रूट् कृते अपि भोगभूमिः एव। स्वीट् फ्रूट् मधुरं फलं चेद् अपि, तिक्तं फलं चेदपि, बिट्टर् इत्युक्ते तिक्तं फलं चेदपि भोगभूमिः, मधुरं फलं चेदपि भोगभूमिः। इदं शरीरम् इति ग्राह्यः। एवं मनुष्यलोके विशेषतः मनुष्यलोके इत्यत्र शङ्कराचार्याः लिखन्ति, न केवलं मनुष्याणाम् अपि तु देवाः अपि कदाचित् क्वचित् कर्माणि कुर्वन्ति इति। वयं पुराणेषु अथवा कुत्रचित् शृणुमः खलु, देवाः अपि कानिचित् कुत्रचित् कर्माणि कुर्वन्ति इति। ते अपि ज्ञानं न प्राप्तवन्तः, अत एव देवलोके तिष्ठन्ति। एवम् पुराणेषु अनेकाः कथाः सन्ति। इदानीं श्लोकं पश्यामः। अधः च ऊर्ध्वं च। वयं भाष्यं पश्यामः चेत् अधः इत्युक्ते किं अस्मिन् श्लोके किं वर्णितम् इत्युक्ते अस्य वृक्षस्य अवयवाः कीदृशाः सन्ति इति अत्र वर्णितमस्ति। तत्र किम् अधः इत्युक्ते शङ्कराचार्याः लिखन्ति, मनुष्यादिभ्यः यावत् स्थावरं मनुष्य आदिभ्यः मनुष्यादारभ्य स्थावरपर्यन्तं। स्थावरमित्युक्ते वृक्षाः सन्ति। तरु गुल्मानि इत्युक्ते बुषस्, स्थारिणी बुषस् इत्यादीनि, एवमेव लताः इत्यादि तावत्पर्यन्तं मनुष्यजन्म, एवमेव पशुजन्म, कीटकजन्म, एवमेव सर्पादि जन्म, सरीसृप इति वदन्ति। सरीसृप इत्युक्ते सर्पादि, दट् इस् क्रालिङ्ग् एनिमल्स्। एवमेव कीटकं भवति, अथवा किमपि मशक इत्यादि जन्म वा, तानि सर्वाण्यपि अधश्च ऊर्ध्वं च इति। अधः इत्युक्ते अधोलोकः मनुष्यादि स्थावरान्तेषु। स्थावरमित्युक्ते वृक्षः, तरु, गुल्म इत्यादीनि। अनन्तरं च ऊर्ध्वं च, अधः च ऊर्ध्वं च। ऊर्ध्वम् इत्युक्ते मनुष्यजन्मनः आरभ्य उपरि लोकाः इत्युक्ते किं तत्र ऊर्ध्वम् आरभ्य ऊर्ध्वं, तत्र ऊर्ध्वं च यावत् ब्रह्मणः, ऊर्ध्वं च यावत् ब्रह्मणः विश्वसृजो धाम। अर्थात् मनुष्यजन्मनः आरभ्य अनेके देवलोकाः सन्ति खलु। गन्धर्वः, किन्नरः, किंपुरुषः इत्यादि अनेके लोकाः सन्ति। अनेकानि जन्मानि इति। तत्र किम् अत्युत्तमं स्थानं किम् इत्युक्ते ब्रह्मलोकः इति। ब्रह्मलोक इत्युक्ते न तु सत्यं ज्ञानमनन्तं ब्रह्म। सत्यं ज्ञानमनन्तं ब्रह्म इत्युक्ते निर्गुणं ब्रह्म, तस्य लोकः एव नास्ति। परन्तु ब्रह्म इत्युक्ते ब्रह्मा इति वदामः खलु।
सगुणब्रह्म इति वदामः। सगुणब्रह्म इत्युक्ते चतुर्मुखब्रह्म। चतुर्मुखब्रह्मलोकः अपि कथम् उपासनेन प्राप्यः, कर्मणा उपासनेन प्राप्यः इति वयं तत्र वेदान्तशास्त्रे पठामः, पुराणेषु कथाः अपि पश्यामः। कश्चित् उदाहरणतया नहुषः इति राजा वर्तते। तत्र महाभारते कथां शृणुमः। किं नहुषः इति राजा वर्तते। कदाचित् इन्द्रस्य पदवी तत्र तत्र वेकेन्सी भवति। इन्द्रस्य पदवी, इन्द्रः पदभ्रष्टः भवति। इन्द्रः कुत्रचित् गत्वा सः आत्मानं निगूहते। निगूहते इत्युक्ते हि हैड्स् हिम्सेल्फ्। तदानीम् इन्द्रस्य पदवी तत्र पदव्यां न कश्चिदस्ति। इन्द्रस्य पदव्यां तत्र रिक्तं पदवी रिक्तं भवितुं नार्हति। तत्र रिक्तम् इत्युक्ते वेकेन्सी भवितुं नार्हति। अतः देवाः सर्वे मिलित्वा कः तत्र इन्द्रपदवीं वोढुं समर्थः अथवा योग्यः इति सर्वत्र सर्वत्र अन्वेषणं कृत्वा तत्र नहुषः नाम अत्यन्तम् उत्तमः राजा आसीत्। तं स्वीकृत्य तत्र देवेन्द्रपदव्यां स्थापितवन्तः। तदानीं तस्य अहङ्कारः जातः। अहङ्कारवशात् कामवशात् सः शापं प्राप्य पुनः भूमौ पतित्वा तत्र किं तत्र सर्परूपेण भूमौ पतति इति वयं महाभारते पश्यामः। एवं पुण्यकर्मणां कारणेन सः इन्द्रपदवीं प्राप्तवान्। एवमेव सर्वे सर्वाः पदव्यः इति वा सर्वाणि स्थानानि इन्द्रपदवी वा यमपदवी वा वरुणपदवी वा इत्यादीनि सर्वाण्यपि कर्मणाम् उपासनां च फलरूपेण प्राप्तानि एव इति सिद्धान्तः। एवमेव चतुर्मुखब्रह्मा अपि अत्यन्तम् उत्तमं कर्माणि करोति। न केवलं कर्माणि, उपासनं कृतवान् इति तत्र विषयः। एवम् ऊर्ध्वम् अधश्च ऊर्ध्वं च प्रसृताः। प्रसृताः इत्युक्ते व्याप्ताः। तस्य शाखाः। शाखाः इत्युक्ते देहाः इति वा स्वीकरोतु अथवा लोकाः इति वा स्वीकरोतु। मनुष्यः कर्माणि कृत्वा किमपि जन्म प्राप्नोति। तस्य लोकः संसारवृक्षस्य वर्णने वृक्षस्य शाखा, तस्य मनुष्यशाखा, द ब्रांच ऑफ मनुष्यास्, द ब्रांच ऑफ देवास्, द ब्रांच ऑफ गन्धर्वास् इत्येवं गन्धर्वाणां काचित् शाखा वर्तते। किन्नराणां काचित् शाखा वर्तते। एवं देवानां काचित् शाखा वर्तते। तस्यां शाखायां कश्चित् नीडः वर्तते। नीडः इत्युक्ते किमपि नेस्ट् वर्तते। तत्र सर्वैः जनैः मिलित्वा स्वजनैः मिलित्वा तत्र सुखं वा दुःखं वा अनुभवति इति अत्र विषयः। प्रसृताः तस्य शाखाः इति एवं तत्र देहाः इत्युक्ते लोकाः, शाखाः। ओके। प्रसृतास्तस्य शाखाः गुणप्रवृद्धाः। गुणप्रवृद्धाः इत्युक्ते सत्त्व रजस्तमो गुणैः प्रवृद्धाः इत्युक्ते वृद्धिं प्राप्ताः। स्थूलीकृताः इति शङ्कराचार्याः लिखन्ति। गुणैः प्रवृद्धाः स्थूलीकृताः इत्युक्ते they are made strong, that is they are made stronger। स्थूलीकृताः उपादानभूतैः। उपादानभूतैः इत्युक्ते गुणाः एव उपादानम् अस्माकं देहानां सर्वेषामपि। एवं गुणानां कारणात् कर्माणि कुर्मः, कर्मणाम् अनुसारेण अयं संसारवृक्षः वर्धते इत्यपि गुणप्रवृद्धाः। एवमेव अर्थात् यावत्पर्यन्तं गुणैः सह अस्माकं सम्पर्कः भवति तावत्पर्यन्तं संसारवृक्षे एव वसामः इति। यावत्पर्यन्तं गुणैः सह सङ्गः वर्तते तावत्पर्यन्तं संसारवृक्षे एव वयं बद्धाः भवामः इति। तत्र गुणप्रवृद्धाः। विषयप्रवालाः। विषयाः इत्युक्ते सेन्स् आब्जेक्ट्स् इति बहुवारम् अयं शब्दः श्रुतम् अस्माभिः। विषयाः इन्द्रियविषयाः। विषयाः इत्युक्ते शब्द स्पर्श रूप रसगन्ध इति। शब्दः इत्युक्ते उत्तमं गानं, कुत्रचित् स्पर्शसुखं वा, शब्दस्पर्श रूप किमपि उत्तमं रूपं वा, स्पर्श रस गन्ध किमपि सम्यक् स्वादु वस्तु वा, सम्यक् घ्राणेन्द्रियस्य आह्लादकं किमपि अन्यद् वस्तु वा, शब्दस्पर्श रूप रसगन्ध इति पञ्च विषयाः सन्ति खलु अस्माकम् इन्द्रियाणां पुरतः। विषयप्रवालाः। प्रवालाः इत्युक्ते आङ्ग्लभाषायां वयं स्प्रौट् इति वदामः अथवा स्माल् शूट्स् अथवा स्प्रौट्स् इति वदामः। एवं प्रवालाः विषयाः एव प्रवालाः। तासु शाखासु स्थित्वा विषयाः एव विषयैः सह सन्निकर्षः भवति।
इन्द्रियाणां विषयैः सह सन्निकर्षः इत्युक्ते काण्टाक्ट् भवति इति वदामः खलु। एवं वृक्षः शाखाः, वृक्षस्य शाखाः, उपशाखाः, तत्र पल्लवाः। पल्लवाः इत्युक्ते प्रवालाः इत्युक्ते पल्लवाः इत्युक्ते शूट्स् अथवा स्प्रौट्स् इति। एवं गुणप्रवृद्धा विषयप्रवालाः। अनन्तरं च एवं शाखाः एवं भवन्ति, वयं मनुष्यशाखां वा, गन्धर्वाणां शाखां वा, देवानां शाखां वा, शूकरशाखां वा, अथवा कुक्कुटशाखां वा, अथवा एवम् अनेकाः शाखाः सन्ति। तस्यां शाखायां प्रविशामः इति। तत्र अस्माकं जीवनं तत्र भवति इति विषयप्रवालाः। अनन्तरं च किम्? अधश्च मूलानि अनुसन्ततानि। अधः च, अत्र अधः च इति शकारप्रयोगः वर्तते। अधः च इत्युक्ते आचार्यैः किं लिखितं? किं तत्र अधश्च शकारप्रयोगात् ऊर्ध्वम् इत्यपि स्वीकर्तव्यमिति। शकारप्रयोगः वर्तते, अतः ऊर्ध्वम् इत्यपि स्वीकर्तव्यम्। अधः च ऊर्ध्वं च मूलानि अनुसन्ततानि। अनुसन्ततानि इत्युक्ते व्याप्तानि, सर्वत्र व्याप्तानि। मूलानि इति शब्दस्य अर्थः कः? बीजानि अथवा बीजाः अथवा रूट्स् इति। कीदृशाः? ऊर्ध्वमूलमिति तत् अन्यदेव। अत्र अस्माकं कर्मणामनुसारेण कर्मानुबन्धीनि मूलानि भवन्ति। कर्मानुबन्धीनि कर्मणाम् अनुबन्धरूपेण उत्पन्नानि, कर्मणां रिजल्ट् रूपेण उत्पन्नानि। अत्र कर्मणाम् अनुबन्धः कीदृशं भवति? कर्मणाम् अनुबन्धः इत्युक्ते रिजल्ट् अथवा फलम्। कर्मणां रिजल्ट् कीदृशं भवति इत्युक्ते द्विविधं भवति। एतत् सम्यक् श्रोतव्यं। कर्मणां फलं द्विविधं भवति। एकं तु पुण्यं पापम् इत्यादिकं। कर्मणां फलं पुण्यं पापम् इति वा वयं पुनः पुनः अनुभवामः। परन्तु कर्मणां फलरूपेण अस्माकं मनसि वासनाः अपि भवन्ति, संस्काराः इत्यपि वदामः। संस्काराः किमपि उत्तमं किमपि कर्म वयं कुर्मः, तत्र संस्काराः जायन्ते। उत्तमाः संस्काराः भवन्ति, अधमाः संस्काराः भवन्ति, एवं संस्काराः जायन्ते। संस्काराः अथवा वासनाः इति। वासनानां कारणात् पुनः कर्माणि कुर्मः। एकवारं जिलेबी खादितं, पुनः जिलेबीं दृष्ट्वा खादनीयम् इति भवति। अथवा एकवारं काचित् उत्तमं कर्म वा अधमं कर्म वा मया कृतं, पुनः विषयप्राप्तेः अनन्तरं तदेव कर्म करणीयम् इति मम मनसि वासना उत्पद्यते। कस्मात् कारणात् इत्युक्ते मम मनसि सुखस्य वासना वर्तते अथवा दुःखस्य वासना वर्तते। किमपि यदि दुःखस्य वासना वर्तते चेत् तान् दूरे एव स्थापयित्वा अहं गमिष्यामि। यदि सुखवासनाः सन्ति चेत् एतत् प्राप्तव्यम् इति मम मनसि वासना कारणात् पुनः कर्माणि करोमि। अतः कर्मानुबन्धीनि, कर्मणाम् अनुबन्धरूपेण जाताः वासनाः पुनः कर्माणि कारयन्ति इति। वासनाः किं कुर्वन्ति? वासनाः कर्माणि कारयन्ति। कर्मफलरूपेण पुनः वासनाः भवन्ति, पुनः कर्मफलं भवति। कर्मफलम् इत्युक्ते जन्म वा जन्म इव भवति, किमपि जन्म वा भवतु। एवं जन्म कर्म एवं चक्ररूपेण एव वसामः इति अत्र विषयः। अधश्च मूलानि अनुसन्ततानि। वृक्षस्य परममूलम् अन्यत्, परममूलम् अव्यक्तमेव। एतानि सर्वाण्यपि अस्माकं कर्मणामनुसारेण उत्पन्नानि, कर्मणां फलरूपेण उत्पन्नानि इति अत्र मूलानि। कानि तानि मूलानि इत्युक्ते अस्माकं मनसि स्थिताः वासनाः एव इति। अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। अत्र शङ्कराचार्याः विशेषतः मनुष्यलोके इति लिखन्ति। विशेषतः इत्युक्ते मनुष्यलोकः एव कर्मभूमिः इदानीम् इति मया इदानीमेव उक्तं खलु। मनुष्यलोकः एव कर्मभूमिः इति। अधश्च मूलानि अनुसन्ततानि अनुप्रविष्टानि कर्मानुबन्धीनि। कर्म धर्माधर्मलक्षणम् अनुबन्धः पश्चाद्भावि येषाम् उद्भूतिम् उद्भवति इति ते लिखन्ति। तानि कर्मानुबन्धीनि मनुष्यलोके विशेषतः इत्युक्ते एस्पेशलि इति आङ्ग्लभाषायां विशेषतः इत्युक्ते तत्र कदाचित् किं मनुष्यस्य बाहुल्येन इति मधुसूदन व्याख्यायां वर्तते। बाहुल्येन
कर्मानुबन्धीनि इति मनुष्याणां हि कर्माधिकारः प्रसिद्धः। मनुष्यलोके देवाः अपि क्वचित् क्वचित् कर्माणि कुर्वन्ति इत्यत्र विषयः। कर्मानुबन्धीनि मनुष्यलोके। अस्मिन् श्लोके किं दृष्टमस्माभिः मुख्यः विषयः? वासनाः पुनः पुनः कर्माणि कारयन्ति, अस्माकं सञ्चितः कर्म अपि वर्धते, पुनः पुनः देहग्रहणं भवति। अन्यस्मिन् नीडे, नीडः इत्युक्ते तत्र नेस्ट्, एकस्मिन् जन्मनि एकस्मिन् नेस्ट् मध्ये, अन्यस्मिन् जन्मनि अन्यस्मिन् नेस्ट् मध्ये, एवम् अस्माकं गतिः भवति इति। तृतीयं श्लोकं पठतु श्रीनिवास, समयः जायमानः वर्तते। तथैवाचार्य। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दुरूढेन छित्त्वा। पुनः विभागः एवमस्ति। न रूपम् अस्य इह तथा उपलभ्यते, न रूपम् अस्य इह तथा उपलभ्यते, तथोपलभ्यते, न अन्तः, न च आदिः, न च सम्प्रतिष्ठा। सम्प्रतिष्ठा इति एकः शब्दः। अश्वत्थम् एनं सुविरूढमूलम् इति एकः शब्दः। सुविरूढमूलम् असङ्गशस्त्रेण इति एकः शब्दः। असङ्गशस्त्रम् असङ्गशस्त्रेण इति। दृढेन छित्त्वा। छित्त्वा अत्र वाक्यसमाप्तिः न जाता। वाक्यस्य समाप्तिः अनन्तरश्लोकेन सह भवति। परन्तु अस्मिन् श्लोके किमुक्तम्? यथा वर्णितमस्ति, यथा अस्य यथा वृक्षस्य वर्णनं एतावत्पर्यन्तं कृतं प्रथमश्लोकद्वये, ज्ञानानन्तरम् एवं न भवति इति। ज्ञानात् प्राक् वृक्षः वर्तते एव। ज्ञानात् प्राक् ऊर्ध्वमूलम् अधःशाखम् इत्यादि वर्तते। कर्मानुबन्धीनि मनुष्यलोके वासनावशात् कर्माणि इत्यादीनि सर्वमपि वर्तते। परन्तु ज्ञानानन्तरम् एवं न भवति इति अस्मिन् श्लोके विषयः। ज्ञानानन्तरं वृक्षः एवं न तिष्ठति, तदेव विषयः, स एव विषयः। न रूपम् अस्य इह तथा उपलभ्यते। तथा इत्युक्ते यथा पूर्वं वर्णितं तथा, यथा पूर्वं वर्णितं तथा न उपलभ्यते। कदा? ज्ञानानन्तरं। इदानीं पश्यामः, न रूपम् अस्य, अस्य इत्युक्ते संसारवृक्षस्य, अस्य संसारवृक्षस्य इह, इह इत्युक्ते शास्त्रे, इह इत्युक्ते अस्मिन् शास्त्रे अथवा ज्ञानानन्तरमिति। इह तथा, तथा इत्युक्ते तत्त्वविचारान् तथा यथा तत्त्वविचारात् प्राक् वर्णितमस्ति, तथा यथा वर्णितमासीत् तथा इदानीं न उपलभ्यते। न तथा। प्ररोचनवाक्येषु बहुविधं वर्णितमस्ति। प्ररोचनवाक्येषु अयं स्वर्गलोकः, अयम् अन्यः लोकः, अयम् अन्यः लोकः, अत्र एतानि सुखानि भवन्ति, अस्मिन् लोके एतानि सुखानि भवन्ति इत्येवं वर्णितं खलु। तत्सर्वमपि नास्ति इति। तथा न उपलभ्यते। इदानीं भाष्यं किञ्चित् पश्यामः। भाष्ये उत्तमा व्याख्या वर्तते तत्र। न रूपम् अस्य इह यथा संसारवृक्षः यथा यथा यस्तु इति न तथा नैव उपलभ्यते। शङ्कराचार्याः लिखन्ति स्वप्न मरीच्युदक मायागन्धर्वनगर समत्वात् इति लिखन्ति। एवं स्वप्नवत्, स्वप्नवत् वयं स्वप्नं पश्यामः, स्वप्नकाले स्वप्नं पश्यामः। अनन्तरं जागरणे किं भवति? जागरणानुक्षणमेव, जागरणस्य अनुक्षणमेव स्वप्नः निर्गच्छति। कदाचित् स्वप्नस्य स्मरणं भवति, कदाचित् स्वप्नस्य स्मरणमपि न भवति। वयं पश्यामः, अस्माकम् अनुभवः एवमस्ति। कदाचित् स्वप्नस्य अनुभवः भवति। प्रातः उत्थाय एवम् आसीत् इति सर्वं स्वप्नं, तत्र सर्वस्य स्वप्नस्य स्मरणं भवति। कदाचित् झटिति स्वप्नस्य अनुक्षणमेव वयं विस्मरामः। परन्तु स्वप्नस्थितिः तावत् तथा न भवति एव। सो जागरणानन्तरं किं भवति? स्वप्नः यथा अपगच्छति, अथवा मरीच्युदक इत्युक्ते, मरीचि इत्युक्ते मरुमरीचिका इति वदामः, मृगतृष्णा इति वदामः। मृगतृष्णा इत्युक्ते आङ्ग्लभाषायां मिराज् इति वदामः, MIRAG, मिराज् इति। तत्र तत्र जलं वर्तते वा न वर्तते, परन्तु तत्र समीपं गच्छामः चेत् अरे इदं मृगतृष्णः, अयं मृगतृष्णः इति वयं जानीमः।
एवं गन्धर्वनगरः गन्धर्वनगरः इत्युक्ते कश्चित् ऐन्द्रजालिकः आगच्छति ऐन्द्रजालिकः इत्युक्ते मेजिशियन् आगत्य किमपि अयं लोकं सृजामि इति अस्माकं पुरतः किमपि लोकं सृजति परन्तु सः लोकः वर्तते वा वस्तुतः न वर्तते एवं स्वप्न मरीच्युदक शंकर भाष्यं भाष्ये किमस्ति स्वप्न मरीच्युदक मायागन्धर्वनगर समत्वात् ज्ञानानन्तरम् एवं भवति इति ज्ञानानन्तरम् अस्माकम् अनुभवः एवं भवति ज्ञानानन्तरं प्रपञ्चः प्रपञ्चदृष्ट्या ज्ञानी न पश्यति कथं पश्यति इत्युक्ते सर्वं खल्विदं ब्रह्म इति ब्रह्मरूपेण एव ब्रह्मणः विवर्तरूपेण एव इदं दृश्यते एतत् सर्वमपि दृश्यम् दृश्य नष्ट दृष्ट नष्टस्वरूपो हि सः इति लिखन्ति शङ्कराचार्याः दृष्ट नष्टस्वरूपः इदानीं दृश्यते परन्तु सम्यक् विचारानन्तरं किं भवति नष्टस्वरूपः तस्य स्वरूपं नष्टं भवति नशि इत्युक्ते नशि अदर्शने इति धातोः अर्थः नशि अदर्शने इति अर्थात् दृश्यते परन्तु नश्यति अनन्तरं ज्ञानानन्तरं एवं न भवति इति न रूपमस्येह तथा तथोपलभ्यते एवं न अन्तः न च आदिः न च सम्प्रतिष्ठा न अन्तः तस्य वृक्षस्य अन्तः एव नास्ति इव दृश्यते तस्य संसारवृक्षस्य परन्तु ज्ञानानन्तरम् अन्तः भवति ज्ञानात् प्राक् अन्तः एव नास्ति न अन्तः न च आदिः अज्ञानस्य आदिः नास्ति परन्तु अन्तः वर्तते नान्तो न चादिः न च सम्प्रतिष्ठा सम्प्रतिष्ठा इत्युक्ते स्थितिः अस्य वृक्षस्य यदा ज्ञानम् उद्भवति ज्ञानानन्तरम् अस्य वृक्षस्य आदिः नास्ति अन्तः नास्ति मध्ये अपि नास्ति यत् यत् मिथ्यावस्तु भवति तस्य आदिः अपि नास्ति अन्तः अपि नास्ति स्थितिः अपि नास्ति कदाचित् नासीत् इति अस्य द्वितीयपादस्य अर्थः कः इत्युक्ते कदाचित् न आसीत् परन्तु अनुभूतिसमये अस्माकं स्वप्नस्य अनुभूतिः भवति स्वप्नसमये तथ्यमिव एव दृश्यते परन्तु स्वप्नानन्तरं स्वप्नस्य आदि नास्ति मध्यमपि नास्ति स्थितिः अपि नास्ति मध्यमपि नास्ति अन्तः अपि नास्ति नान्तो न चादिर्न च सम्प्रतिष्ठा इत्युक्ते अस्य संसारवृक्षस्य मिथ्याभूतस्य इति स्वीकरणीयम् अस्य संसारवृक्षस्य मिथ्याभूतस्य मिथ्या इत्युक्ते सम्पूर्णतया नास्ति इति न पूर्णतया नास्ति इति न परन्तु व्यवहारसमये वर्तते अत एव व्यावहारिकसत्ता इति वदामः व्यावहारिकसत्ता किं पारमार्थिक न प्रातिभासिकसत्ता इति वर्तते प्रातिभासिकसत्ता व्यावहारिकसत्ता पारमार्थिकसत्ता इति सत्ता त्रयं वेदान्तशास्त्रे वर्णितमस्ति खलु तत्र प्रातिभासिकसत्ता इत्युक्ते स्वप्नवत् स्वप्नानन्तरं वयं किं पश्यामः चेत् तत्र न वर्तते व्यावहारिकसत्ता व्यवहारसमये लोकः वर्तते अहं किमपि रैल्वे स्टेशन् गच्छामि अथवा एर्पोर्ट् गच्छामि मम पास्पोर्ट् इत्यादिकं तत्र दर्शनीयं भवति एवं न अहं मिथ्यास्वरूपः इति न वक्तुं शक्नोमि एवं व्यवहारसमये एतत् वर्तते परन्तु ज्ञानानन्तरं सर्वमपि लीलारूपेण वा मायारूपेण वा जीवः पण्डितः अथवा ज्ञानी पश्यति इति पारमार्थिकसत्ता इत्युक्ते सर्वमपि सत्यं ज्ञानमनन्तम् इति एकमेव सत्यं प्रपञ्चं सर्वमपि ब्रह्मरूपेण पश्यति इति वेदान्तशास्त्रं वदति खलु एवम् अत्र ज्ञानानन्तरमस्य वृक्षस्य किं भवति ज्ञानात् प्राक् आदिः अनादि अज्ञानम् अनादि इत्यादीनि सर्वाणि वदामः ज्ञानानन्तरं किं भवति तस्य वृक्षस्य आदिः अपि नास्ति अन्तः नास्ति स्थितिः अपि नास्ति इति नान्तो न चादिर्न च सम्प्रतिष्ठा एवमेव अश्वत्थम् एनं सुविरूढमूलम् एनम् अश्वत्थं किं करणीयं द्वितीय एकवचनम् एनम् अश्वत्थं किं करणीयम् असङ्गशस्त्रेण चित्वा किमपि अन्यत् करणीयमिति अग्रे वर्णयति सुविरूढमूलम् इत्युक्ते सम्यक् विरूढम् इत्युक्ते किं किं रूढ इति रोह इति शब्दस्य कृतप्रत्ययः खलु रूढ आरूढः इति वदामः एवम् आरूढः अश्वारूढः इव विरूढः विरूढः इत्युक्ते विशेषण इति वा किमस्ति
सुदृढ़ानि मूलानि विरूढ़ानि सुष्टु विरूढ़ानि सुविरूढ़मूलं सुष्टु सु इत्युक्ते सुष्टु विरूढ़ानि विरोहं गतानि सुदृढ़ानि मूलानि सम्यक् सम्यक् वेल् रूटेड् इति आङ्ग्लभाषायां वदामः एवं सुविरूढमूलम् अश्वत्थमेनं सम्यक् सुष्ठु विरूढं मूलम् एतम् एनम् अश्वत्थं चित्वा सबीजमुद्धृत्य इति शङ्कराचार्याः लिखन्ति चित्वा संसारवृक्षं सबीजं बीजः कः माया एव अव्यक्तमेव बीजम् अर्थात् अज्ञानस्य निर्मूलनं कृत्वा इति अज्ञानस्य निर्मूलनं कृत्वा असङ्गशस्त्रेण दृढेन असङ्गशस्त्रं किम् शङ्कराचार्याः किं लिखन्ति इत्युक्ते पुत्र वित्त लोकैषणादिभ्यः व्युत्थानम् असङ्गः अस्माकं सङ्गः सर्वदा भवति क्लास् अनन्तरमेव मम सङ्गः कथं भवति इत्युक्ते मम गृहं मम भार्या मम किमपि अन्यत् मम किमपि अन्यत् वस्तु इति मम मम इति वस्तु भवति एव दारैषणा वित्तैषणा पुत्रैषणा इति वर्तते खलु अत्र पुत्र वित्त लोकैषण पुत्रैषणा एवन्ते इत्युक्ते अहं पुत्रं प्राप्स्यामि पुत्रः उत्तमानि कर्माणि करोति अहं पुत्रस्य कर्मणां कारणेन अहम् उत्तमलोकं प्राप्स्यामि इति पुत्रः अपुत्रस्य गतिर्नास्ति इति वदन्ति खलु अत एव पूर्वस्मिन् काले पुत्रः इत्युक्ते ओ अयं पुत्रः एव मां रक्षति इति भावना आसीत् इदानीन्तनकाले वयमपि कर्माणि न कुर्मः पुत्राः अपि न कर्माणि कुर्वन्ति लोकान् प्राप्स्यामः वा न वा इति न जानीमः अत एव ज्ञानं सम्पादनीयमिति यत्किञ्चित् ज्ञानं सम्पादनीयमिति पुत्र वित्र लोकैषण वित्तैषण धनमधिकृत्य धनं इतोपि सम्पादनीयम् इतोपि वयं सर्वदा पश्यामः पदवी निवृत्त्यनन्तरमपि सर्वे जनाः अत्यन्तम् ऊर्ध्वाः यावत् न भवन्ति तावत् पर्यन्तं कर्माणि इत्युक्ते वित्तार्थं धनार्थं कर्माणि कुर्वन्ति एव एवं वित्तैषण लोकैषण लोकः सर्वे लोके जनाः सर्वे अपि मां प्रशंसेयुः इति लोकैषण यत्र कुत्रापि अहं गच्छामि आदरेण जनाः स्वागतं कुर्वन्ति इत्येवं भवति चेत् सम्यक् भवति मम सन्तोषः भवति इति लोकैषणा भवति अस्माकं सर्वेषामपि तेभ्यः व्युत्थाय मीन्स् हेविंग रिजन अबव इति ल्यप् प्रत्ययः व्युत्थाय व्युत्थानं लोकैषणादिभ्यः व्युत्थानं किम् असङ्गः असङ्गशब्दस्य अर्थः एषणादिभ्यः व्युत्थानम् इति ते लिखन्ति एवं तादृशेन तदेव शस्त्रं व्युत्थानमेव शस्त्रं शस्त्रम् इत्युक्ते छेदन किं तत्र साधनं वृक्षं छेत्तुं साधनं किम् इत्युक्ते असङ्गशस्त्रमेव वृक्षं छेत्तुं साधनम् इति असङ्गशस्त्रेण दृढेन छित्त्वा अत्र शङ्कराचार्याः अन्यमपि विशेषणं तत्र लिखन्ति कीदृशं यदि शस्त्रं सम्यक् शितं नास्ति चेत् शितम् इत्युक्ते शार्प् नास्ति चेत् कथं छेत्तुं शक्नोति अतः विवेक अभ्यासाश्मनिशितेन इति लिखन्ति विवेकाभ्यास अश्म निशितेन अश्म इत्युक्ते स्टोन् यदि शस्त्रस्य किं शार्पनिङ्ग् करणीयं चेत् तत्र नैशित्यम् इति वा तत्र निशितं नास्ति चेत् किं करणीयम् उपलस्य अथवा उपलः इत्युक्ते अपि स्टोन् एव उपलः इत्युक्ते तत्र किं स्टोन् शार्पनिङ्ग् स्टोन् नैफ् शार्पनिङ्ग् स्टोन् वर्तते तस्य उपरि वयम् एवं निशितं शस्त्रं चालयित्वा निशितं कुर्मः वि शार्पन् दि सोर्ड् एवं तत्र अश्म किम् अत्र अस्मिन् विषये अस्मिन् सन्दर्भे इत्युक्ते विवेकाभ्यासः एव विवेकाभ्यासः इत्युक्ते सर्वदा यद्यपि वयम् एकवारं वेदान्तशास्त्रं शृणुमः तत् मनसि न तिष्ठति पुनः विवेकाभ्यासः करणीयः एवमेव वैराग्याभ्यासः करणीयः असङ्गशस्त्रेण विवेकेन वैराग्येण च असङ्गः भवति असङ्गः दृढं भवति अथवा निशितं भवति यदा असङ्गशस्त्रं निशितं भवति शङ्कराचार्याणां व्याख्यायां विवेक अभ्यासाश्म
निशितेन अभ्यास एव विवेकाभ्यास एव अश्म इत्युक्ते स्टोन् तत्र निशितेन तीक्ष्णीकृतेन इति निशितम् इत्युक्ते तीक्ष्णीकृतम् इट् इस् शार्पण्ड् इति तेन शस्त्रेण यदि वयं छेदनं कुर्मः चेत् तत् सम्यक् वृक्षः सम्यक् छेदितः भवति अथवा छिन्नः भवति इति छिन्नः भवति असङ्गशस्त्रेण दृढेन छित्त्वा तूष्णीं छेदने किं भवति पुनः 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 प्ररोहति खलु अत एव शङ्कराचार्याः लिखन्ति सबीजम् उद्धृत्य न केवलम् उपरि उपरि छेदनम् अपि तु समूलं वृक्षस्य मूलमपि छेदनीयं वृक्षस्य मूलमपि तत्र उपरि निर्मूलनीयम् इति वदामः खलु निर्मूलनीयम् इत्युक्ते मूलमपि नास्ति इति तत्र सबीजमुद्धृत्य वयं तिष्ठामः चेत् ज्ञानं प्राप्य ज्ञानासिना अथवा ज्ञानशस्त्रेण एवं सम्यक् निशितेन शस्त्रेण वयं वृक्षस्य मूलमपि निर्मूलनं कुर्मः तदा एव किं भवति इति अग्रिमश्लोके श्रीकृष्णः वक्ष्यति तदा अनन्तरं ततः पदं परिमार्गितव्यमिति एवं तदनन्तरं यदि वयं सङ्गशस्त्रेण एवं कुर्मः चेत् तदानीं वयं मोक्षपदवीं प्राप्नुमः इति तत्र अग्रिमश्लोके वर्तते अग्रिमश्लोकम् किं कक्षायां वयं पठिष्यामः तत्र कश्चित् प्रश्नः वर्तते वा धन्यवादः आचार्य प्रश्नः नास्ति आचार्य तर्हि विरमामः हरिः ओं तत्सत्